प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवेनाति भवे भवस्वमा भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतगमनाय नमो मनोन्मनाय नमः। अघोरेभ्यो घोरेभ्यो घोरघोरतेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। सेनानाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतये उमापतये पशुपतये नमो नमः। कृतगुं सत्यम्बरं ब्रह्म पुरुषं कृष्णपिङ्गलं निधनपतये नमः। मिथनरूपाय वै नमो नमः। सर्वो वै रुद्रस्तस्मै रुद्राय नमो अस्तु। पुरुषो वै रुद्रः सन्महो नमो नमः। विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं च यत् सर्वोऽप्येष रुद्रस्तस्मै रुद्राय नमो अस्तु। राय प्रचेतसे मेषवाय तव्यसे ओचे वसन्तमगुं हृदे सर्वोऽप्येष रुद्रस्तस्मै रुद्राय नमो अस्तु। ॐ त्र्यम्बकं यजामः इत्याह मृत्योर्मोक्षेयमामृतात् जगावेतदाः। उत्किरन्ते भगस्य लेप्सन्ते मोते कृत्वा सजन्ते तथा जनन्दते वशं करोति तादृगेव तत् एष ते रुद्रभाग इत्याह निरवत्ये अप्रतीक्षमायन्ते अपः परिषञ्चते रुद्रस्यान्तर्हित्ये प्रवाहेते अस्मान् लोकाच्यवन्ते ये त्र्यम्बकैश्चरन्ते आदित्यं चरं पुनरेत्य निर्वपति इयं वा अदितिः अस्यामेव प्रतिष्ठन्ति। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्तमास्ताय दुःखक्षयकरो भव। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्त्वत्समारम्भान् मयि यत्तपरो भवेत्। हर हर महादेव।